त्वत्पुरीमभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्धन् निखिलयतु भटैः यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तम् तावत् त्वरितमुपगतः कण्टितप्रायसैन्यं सौभेषन्तरुन्धाः स च किल गतया शार्ङ्गमभ्रंशयते मायातातं यहिंसीतपि तव पुरतः तत्त्वयापि क्षणार्धं तदिदमवमतं व्यास एव न्यषेधीत् क्षिप्त्वाधः क्षिप्त्वा सौभं कथा चूनित मोधघनिधौ मंशुसाल्व्येऽपि चक्रेण उत्कृते दन्धवक् प्रसभमभिपतन्ने अभ्यमुञ्चद्गदान्ते कौमोदक्याहतोसावपि सुकृतनिदिश्चैद्यवत् प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसा मोक्षणार्थो वतारः त्वय्या याथेत जाते किल कुरु सतसि द्योतके संयतायाः क्रन्थन्ध्यायाज्ञसेन्याः सकर्णमकृथाः चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वां सज मुनिचकितद्रौपदी चिन्तितोऽथ प्राप्तशाखान्नमश्नन् मुनिघणमकृताः तृप्तिमन्दं वनान्ते युद्धोद्योगेऽथ मन्त्रे मिलति सतीव्रतः पल्कुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमघमःत्यकृत्पाण्डवार्थं भीष्मद्रोणातिमान्ये तव खलु वचने दिकृते कौ गौरवेण व्यावृण्वन्विश्वरूपं मुनिसतसि पुरीं शोभयित्वा गतोऽभूः

धर्म्यं युद्धं चरेति प्रकृतिमनयथा दर्शयन् विश्वरूपं भक्तो तं सेथ भीष्मे तव धरणि भरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दति अयुतसमधिकं प्राप्तसाते च पार्थे निश्श्रत्व प्रतिज्ञां विजहतरिवरं धारयन् क्रोधशाली इवाधावन् प्राज्ञलिन्तं प्राज्ञलि तं पाखाः शिरसा मतः वीक्ष्य मोधात युद्धे हस्ते वैष्णवास्त्रं वक्षस्या दत्तचक्रस्थित रविमहा प्रार्थयर् सिन्धुराजम् नाकास्त्रे कर्णमुक्त्य श्रुतिमवनमयन् केवलं कृत्तमौलिम् तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानाम काशीत् युद्धादौ तीर्थगामी स खलु हलधरः नैमिषक्षेत्रमिच्छन् अप्रत्युत्थायि ्रुधथ सुतं तत्पदे कल्पयित्वा यज्ञं पल्वलं पर्वणि परिधलयन् स्थानतीर्थोरणान्ते रणते सम्प्राप्तो भीम दुर्योधन रणमशमं वीक्षया तः पुरीं संसुप्तद्रौपदेय शपणः तधियं त्रौणिमेत्यत्वदुक्त्या तन्मुक्थं ब्रह्ममस्त्रं समहृतविजयः मौलिरत्नं झजह्रे उच्छित्यै पाण्डवानां पुनरपि छत् विशथि उत्तरागर्भमस्त्रे रक्षन्नङ्कुष्ठमात्रघा गिलझठ रमघाः चक्रपाणिर्विभो विभोत्वं। धर्मौघं धर्मसूनोः अभिधतखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्म त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकान्त्वं पवनपुरपते पाहि मां